ॐ नमः शिवाय। ॐ नमः शिवाय। हिमगिरि दुहिता देवी तपः करोति शान्तया। ॐ नमः शिवाय इति जपति भक्ति भावतः। दीर्घकालं स्थितवती न चलति तस्याः मनः। तुष्टो भूत्वा महादेवः ददर्श तां कृपानिधिः। भस्मलेपित विग्रह चन्द्रशेखरः शम्भु। नन्दीगणसमायुक्तः आगच्छति हिमालयम्। देवा गायन्ति तत्रैव दुन्दुभिः नादयन्ति। पुष्पवृष्टि पतत्याकाशात् मङ्गलं भवति सर्वत्र। अग्निसाक्षी विराजते वेदमन्त्राः प्रवर्तन्ते। सप्तपदी क्रियते दिव्या शिव पार्वत्योः सन्निधौ। मालं दत्त्वा हर्षेण उभौ स्मितमुखौ स्थितौ। एष विवाह पावनः लोकानां मङ्गलप्रदः। हर हर महादेव जय जय पार्वती। शिव शक्ति एक रूपे रक्षतां नः सदा। शिव शक्त्या युक्तो यदि भवति सृष्टिकर्ता। तयोर्मिलनं दिव्यं जगताधारः।